श्रीवरद गणेश कवच श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधां विनियोगः। ओम अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगः। ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनु। प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम। पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मोदकाशनः। द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां। गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः। ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः। कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः। जङ्घे मम विकर्तो व्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम। विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः। विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः। दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः। प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथे व्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः। ओम ओम राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु। इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः। अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च। तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी। यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत्। इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि
वज्रपञ्जरकाभिधां विनियोगः। ओम अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्री भैरवऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवच पाठे विनियोगः। ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनु प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनां व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ओम ओम राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधां विनियोगः। ओम अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्री भैरवऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता
गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्र विद्या सिद्ध्यर्थे महागणपति वज्र पंजर कवच पाठे विनियोगः ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनु प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्री पुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधां विनियोगः। ॐ अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्री भैरवऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्या सिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगः। ध्यानं विघ्नेशं विश्ववन्द्यं
सुविपुलयशं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनु प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनां व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधां विनियोगः। ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रीं छन्दः श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः। ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनु
प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्री पुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात् पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी। श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधां विनियोगः। ॐ अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्री भैरव ऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवच पाठे विनियोगः। ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनु प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि।
ओम श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेवतु हेरम्बो गण्डौ मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः कटिमनन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनां व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः ॐ अस्य श्रीमहागणपतिवज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रीं छन्दः श्रीमहागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपतिवज्रपञ्जरकवचपाठे विनियोगः ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम
पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातु चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनान्ते व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनान्तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी श्रीगणेशाय नमः। श्रीभैरव उवाच महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः ॐ अस्य श्री महागणपति वज्रपञ्जरकवचस्य श्री भैरव ऋषिः गायत्रीं छन्दः श्री महागणपतिर्देवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यासिद्ध्यर्थे महागणपति वज्रपञ्जरकवच पाठे विनियोगः ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वासुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनान्तरायामितभयमशनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुतिमेव तु हेरम्बो गण्डो मोदकाशनः द्वे मातरो मुखं पातु
चाधरौ पात्वरिन्दं दन्तान् ममेकदन्तो व्यात् वक्रतुण्डोऽवताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनोऽवतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरो ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्यान् जयन्तः पार्श्वयुग्मकं प्रद्युम्नो मेऽवतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिश्नं वीरेश्वरोऽवतु मेढे मेऽवतु सौभाग्यो भृङ्गिरीटे च गुह्यकं विराटकोऽवतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यात् गुल्फावन्त्यगणोऽवतु पादौ चित्तगणः पातु पादाधो लोहितोऽवतु पादपृष्ठं सुन्दरो व्यात् नूपुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सुप्तगणोऽवतु पादादिर्मूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यत्स्थानं गणेशस्तत्सदावतु पूर्वे मां ह्रीं करालो व्यादाग्रे ये विकरालकः दक्षिणे पातु संहारो नैऋते रुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सिताशुव्या देशान्यामसितात्मकः प्रभाते शतपत्रो व्यात् सहस्रारस्तु मध्यमे दन्तमालादिनां ते व्या निशिपात्रं सदावतु कलशो मां निशीथेव्या निशां ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुग्मं च मद्वपुः ॐ ॐ राजकुले हं रणभये ह्रीं ह्रीं कद्युतेवतात् श्रीं श्रीं शत्रुगृहे शशं जलभये क्लीं क्लीं वनां तेवतु ग्लौं ग्लूं ग्लें ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गगौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेशोऽवतु इतेतं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात् तु कवचं पुण्यं पठेद्वाधारयेत् सदा तस्य सिद्धिर्महादेवी करस्थापारलौकिकी यम यम कामदेते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठे नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतिः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत् परमेश्वरी।